अथ श्री ललिता पंचकम्। प्रातः स्मरामि ललिता वदनारविन्दम्, बिम्बाधरं पृथुलमौक्तिकशोभिनासम्, आकर्णदीर्घनयनं मणिकुण्डलाढ्यम्, मन्दस्मितं मृगमदोज्ज्वलभालदेशम्। प्रातर्भजामि ललिताभुजकल्पवल्लीम्, रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम्, माणिक्यहेमवलयाङ्गदशोभमानाम्, पुण्ड्रेक्षु चापकुसुमेषु विणीदधानाम्। प्रातर्नमामि ललिता चरणारविन्दम्, भक्तेष्टदाननिरतं भवसिन्धुपोतम्। पद्मासनादिसुरनायकपूजनीयम्, पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम्। प्रातः स्तुवे परशिवां ललितां भवानीं, त्रय्यन्तवेदविभवां करुणानवद्याम्। विश्वस्य सृष्टिविलयस्थितिहेतुभूतां, विद्येश्वरीं निगमवाङ्मनसातिदूराम्। प्रातर्वदामि ललिते तव पुण्यनाम, कामेश्वरीति कमलेति महेश्वरीति, श्रीशाम्भवीति जगतां जननी परेति, वाग्देवतेति वचसा त्रिपुरेश्वरीति। यः श्लोकपञ्चकमिदं ललिताम्बिकायाः, सौभाग्यदं सुललितं पठति प्रभाते, तस्मै ददाति ललिता झटिति प्रसन्ना, विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्, विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्। प्रातः स्मरामि ललिता वदनारविन्दम्, बिम्बाधरं पृथुलमौक्तिकशोभिनासम्, आकर्णदीर्घनयनं मणिकुण्डलाढ्यम्, मन्दस्मितं मृगमदोज्ज्वलभालदेशम्। प्रातर्भजामि ललिताभुजकल्पवल्लीम्, रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम्, माणिक्यहेमवलयाङ्गदशोभमानाम्, पुण्ड्रेक्षु चापकुसुमेषु विणीदधानाम्। प्रातर्नमामि ललिता चरणारविन्दम्, भक्तेष्टदाननिरतं भवसिन्धुपोतम्। पद्मासनादिसुरनायकपूजनीयम्, पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम्। प्रातः स्तुवे परशिवां ललितां भवानीं, त्रय्यन्तवेदविभवां करुणानवद्याम्। विश्वस्य सृष्टिविलयस्थितिहेतुभूतां, विद्येश्वरीं निगमवाङ्मनसातिदूराम्। प्रातर्वदामि ललिते तव पुण्यनाम, कामेश्वरीति कमलेति महेश्वरीति, श्रीशाम्भवीति जगतां जननी परेति, वाग्देवतेति वचसा त्रिपुरेश्वरीति। यः श्लोकपञ्चकमिदं ललिताम्बिकायाः, सौभाग्यदं सुललितं पठति प्रभाते, तस्मै ददाति ललिता झटिति प्रसन्ना, विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्, विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम्। प्रातः स्मरामि ललिता वदनारविन्दम्,
बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीम् रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षु चापकुसुमेषु विणीदधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माकुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीम् रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षु चापकुसुमेषु विणीदधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माकुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम्
मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीम् रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षु चापकुसुमेषु गिणीदधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूताम् विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिं विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीम् रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षु चापकुसुमेषु गिणीदधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूताम् विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिं विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् प्रातः स्मरामि ललिता वदनारविन्दम् बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीम्
रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षु चापकुसुमेषु विणीदधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूताम् विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिं विद्यां श्रियं विमलसौख्यमनन्तकीर्तिं प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीम् रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षु चापकुसुमेषु विणीदधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातः स्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूताम् विद्येश्वरीं निगमवाङ्मनसातिदूराम् प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिं विद्यां श्रियं विमलसौख्यमनन्तकीर्तिं प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीम् रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रे
चापकुसुमेषु विनिदधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातःस्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूरां प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिं विद्यां श्रियं विमलसौख्यमनन्तकीर्तिं प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं पृथुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यम् मन्दस्मितं मृगमदोज्ज्वलभालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीं रक्ताङ्गुलीयलसदङ्गुलिपल्लवाढ्याम् माणिक्यहेमवलयाङ्गदशोभमानाम् पुण्ड्रेक्षुचापकुसुमेषु विनिदधानाम् प्रातर्नमामि ललिताचरणारविन्दम् भक्तेष्टदाननिरतं भवसिन्धुपोतम् पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वजसुदर्शनलाञ्छनाढ्यम् प्रातःस्तुवे परशिवां ललितां भवानीं त्रय्यन्तवेदविभवां करुणानवद्याम् विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विद्येश्वरीं निगमवाङ्मनसातिदूरां प्रातर्वदामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यः श्लोकपञ्चकमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठति प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्तिं विद्यां श्रियं विमलसौख्यमनन्तकीर्तिम् इति श्रीमच्छङ्कराचार्यकृतं ललिता पञ्चकं सम्पूर्णम्।